ॐ हेतुकक्षेत्रपालाय नमः। ॐ त्रिपुरान्तकक्षेत्रपालाय नमः। ॐ वेतालक्षेत्रपालाय नमः। ॐ अग्निजिह्वाक्षेत्रपालाय नमः। ॐ कालान्तकक्षेत्रपालाय नमः। ॐ कपालिक्षेत्रपालाय नमः। ॐ एकपादक्षेत्रपालाय नमः। ॐ भीमरूपक्षेत्रपालाय नमः। ॐ मालेयक्षेत्रपालाय नमः। ॐ हाटकेश्वरक्षेत्रपालाय नमः। ॐ हेतुकक्षेत्रपालाय नमः। ॐ त्रिपुरान्तकक्षेत्रपालाय नमः। ॐ वेतालक्षेत्रपालाय नमः। ॐ अग्निजिह्वाक्षेत्रपालाय नमः। ॐ कालान्तकक्षेत्रपालाय नमः। ॐ कपालिक्षेत्रपालाय नमः। ॐ एकपादक्षेत्रपालाय नमः। ॐ भीमरूपक्षेत्रपालाय नमः। ॐ मालेयक्षेत्रपालाय नमः। ॐ हाटकेश्वरक्षेत्रपालाय नमः। ॐ हेतुकक्षेत्रपालाय नमः। ॐ त्रिपुरान्तकक्षेत्रपालाय नमः। ॐ वेतालक्षेत्रपालाय नमः। ॐ अग्निजिह्वाक्षेत्रपालाय नमः। ॐ कालान्तकक्षेत्रपालाय नमः। ॐ कपालिक्षेत्रपालाय नमः। ॐ एकपादक्षेत्रपालाय नमः। ॐ भीमरूपक्षेत्रपालाय नमः। ॐ मालेयक्षेत्रपालाय नमः। ॐ हाटकेश्वरक्षेत्रपालाय नमः। ॐ हेतुकक्षेत्रपालाय नमः। ॐ त्रिपुरान्तकक्षेत्रपालाय नमः। ॐ वेतालक्षेत्रपालाय नमः। ॐ अग्निजिह्वाक्षेत्रपालाय नमः। ॐ कालान्तकक्षेत्रपालाय नमः। ॐ कपालिक्षेत्रपालाय नमः। ॐ एकपादक्षेत्रपालाय नमः। ॐ भीमरूपक्षेत्रपालाय नमः। ॐ मालेयक्षेत्रपालाय नमः। ॐ हाटकेश्वरक्षेत्रपालाय नमः। ॐ हेतुकक्षेत्रपालाय नमः। ॐ त्रिपुरान्तकक्षेत्रपालाय नमः। ॐ वेतालक्षेत्रपालाय नमः। ॐ अग्निजिह्वाक्षेत्रपालाय नमः। ॐ कालान्तकक्षेत्रपालाय नमः। ॐ कपालिक्षेत्रपालाय नमः। ॐ एकपादक्षेत्रपालाय नमः। ॐ भीमरूपक्षेत्रपालाय नमः। ॐ मालेयक्षेत्रपालाय नमः। ॐ हाटकेश्वरक्षेत्रपालाय नमः। ॐ हेतुकक्षेत्रपालाय नमः। ॐ त्रिपुरान्तकक्षेत्रपालाय नमः। ॐ वेतालक्षेत्रपालाय नमः। ॐ अग्निजिह्वाक्षेत्रपालाय नमः। ॐ कालान्तकक्षेत्रपालाय नमः। ॐ कपालिक्षेत्रपालाय नमः। ॐ एकपादक्षेत्रपालाय नमः। ॐ भीमरूपक्षेत्रपालाय नमः। ॐ मालेयक्षेत्रपालाय नमः। ॐ हाटकेश्वरक्षेत्रपालाय नमः। ॐ हेतुकक्षेत्रपालाय नमः। ॐ त्रिपुरान्तकक्षेत्रपालाय नमः। ॐ वेतालक्षेत्रपालाय नमः। ॐ अग्निजिह्वाक्षेत्रपालाय नमः। ॐ कालान्तकक्षेत्रपालाय नमः। ॐ कपालिक्षेत्रपालाय नमः। ॐ एकपादक्षेत्रपालाय नमः। ॐ भीमरूपक्षेत्रपालाय नमः। ॐ मालेयक्षेत्रपालाय नमः। ॐ हाटकेश्वरक्षेत्रपालाय नमः।